हरिः ॐ। अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सस्तिश्वकाः सुभद्रेकाङ्कां पेलवासिनीं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरे नारायणि नमोऽस्तु ते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चन्दनं त्वां गन्धर्वा अखणौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विदमान्यक्ष्मादमुच्यतो। चन्दनम् अर्पयामि। अक्षण्णमे मदन्तैषवप्रिया अधोखतो अस्तोखत स्वभानवो विप्राणविष्टयामते जो जान्वेन्द्र ते हरे। चन्दनस्योपरि अक्षताम् अर्पयामि। अहिरेव भोगैः प्रजेते बाहुञ्जाय हेतिं परिबाधमानः हस्तग्नोद्विश्वाभयुनान् विद्वान् पुमां पुमाग्गुसं परिपातुद्विश्वतः। सौभाग्यद्रव्यम् अर्पयामि। ऋतुकालोद्भव प्राप्त पुष्प अर्पणम्। माल्यादेन सुगन्धेन मालत्यादिनि वै प्रभो मया रथानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भव प्राप्त पुष्पम् अर्पयामि। सायंकाले नैवेद्यं निवेदयामि।